वैशेषिक दर्शने प्रशस्तपाद भाष्यानुसारेण संयोगस्य विषये किञ्चित् उच्यते. संयोगः इति गुणः. तत्र संयुक्त प्रत्यय निमित्तः संयोगः इति उक्तम्. संयुक्त प्रत्यय निमित्तत्वं नाम यथाश्रुतं प्रतीयते इमौ संयुक्तौ इत्यादि प्रत्यय निमित्तत्वं तादृश प्रत्यय निमित्तः कश्चित् पदार्थः संयोगः इति. तादृश प्रत्यय विषयश्च इति. इदानीम् इमौ संयुक्तौ इत्यादि प्रतीतिविषयत्वेन संयोगः साध्यते. तत्र एवं प्रश्नः भविष्यति, अतिरिक्तः पदार्थः तत्र विषयः मास्तु, किन्तु सान्तरयोः आन्तर्याभावः एव तत्र विषयः. सान्तरयोः यत् यः यः आन्तर्याभावः स एव संयुक्तौ इति प्रतीतिविषयः. पूर्वं सान्तरयोः नाम व्यवहितयोः यद् व्यवधानं भवति, अव्यवधानं यद् जायते तदेव अव्यवधानं संयुक्तौ इति प्रतीतिविषयः. व्यवधानाभाव एव संयोगः भवति. तेजोभावः तेजोभावः इतिवत् व्यवधानं नाम कश्चन अभावः एव. सत्यम् आदावेव किञ्चित् व्यवधानमपि अभाव एव. व्यवधानमपि अभाव एव तदभावोऽपि पुनः अभाव एव. न व्यवधानम् इति तु पदार्थान्तरमेव स्वीकृतमस्ति. तर्हि समानतैव आगता खलु, संयोगे एव स्वीक्रियताम्. तदभावः इति. इदानीम् आक्षेपस्य बीजम् इदमेव, व्यवधानमिति कश्चित् अभावः. किञ्चित् व्याकरणसम्प्रदाये संयोगसंज्ञासूत्रे अविद्यमानम् अन्तरं येषाम् अविद्यमाना अन्तरा येषाम् इति विग्रहद्वयं प्रदर्श्य व्यवधायकवस्त्वन्तराभावः. व्यवधानाभावः इत्युक्ते व्यवधायकवस्त्वन्तराभावः इत्युच्यते. तथा सति व्यवधायकं वस्त्वन्तरं प्रसिद्धं, व्यवधानं नाम किम् इत्युक्ते अप्रसिद्धं भवति. परन्तु व्यवधानं जीवितं भवति, तत् अभावरूपमेव स्वीकर्तव्यं. देशव्यवधानं कालव्यवधानं, कालविशेष एव व्यवधानं, देशविशेष एव व्यवधानं पदार्थयो मध्ये. आचार्यः देशविशेषः एव व्यवधानम् इति उक्तः. देशविशेषः एव व्यवधानं. यः मध्ये विद्यमानः यः देशः, अनयोः हस्तयोः व्यवधानमस्ति. अयं देशः न अयं देशः देशविशेषः सम्बन्धः. यस्मिन् काले घटाभाववद् भूतलम् इति प्रमाणं भवति स कालः. सत्यम् आचार्यः एवं रीत्या उच्यते चेत् द्वयोः पदार्थयोः देशविशेष संयोगेन वृत्तित्वमेव आदाय उपादनीयः. तेन संयोगः आगतः एव. पुनः संयोगमनादाय व्यवधानमपि उपादयितुं न शक्यते. तावत्पर्यन्तं किमन् कृते गम्यते, वस्तुद्वयमध्ये देशविशेषः व्यवधानम्. तत्रापि ते पृच्छन्ति वस्तुद्वयमध्ये देशविशेषे खलु वस्तुद्वयं प्रसिद्धं भवेत्, तर्हि संयोगः दैशिकविशेषणता एव खलु सम्बन्धः. दैशिकविशेषणता सम्बन्धः सम्भवति खलु देशः. एवं आचार्यः अत्र संयोगोऽप्यस्ति संयोगाभावोऽप्यस्ति. आचार्यः व्यवहितयोरेव संयोगः नैयायिकैः स्वीक्रियते. पूर्वं ये व्यवहिताः तेषामेव संयोगः स्वीक्रियते. इदमपि अस्ति व्यवहितयोरेव संयोगः इत्यपि नियमः. सान्तरयोः अव्यवधानः, सान्तरयोः किम् आन्तर्याभावः. तत्र अयमेव प्रश्नः, आन्तर्याभावः इति कः पदार्थः, संश्लेषविशेषः अथवा अभावविशेषो वा?
यदि संश्लेष विशेषः तर्हि केवलं शब्दभेदेव जातः सैव संश्लेषः संयोगः इति उच्यते तदपेक्षया अन्यत् किमपि नास्ति यदि अभाव विशेषः चेत् अभाव विशेष प्रयोजकं किं वक्तव्यं प्रतियोगिकः सः अभावः किं प्रयुक्तः इति अवश्यं वक्तव्यं यत् प्रयुक्तः स एव संयोगः जातः तदपेक्षया अन्यः नास्ति तत्र अग्रे प्रश्नः यद्वशात् संयोगः भवति स एव पदार्थः आन्तर्याभावप्रयोजकः इति वक्तव्यं चेत् सा क्रिया एकं पदार्थं तस्मात् देशात् किं व्यवधानेन विना संश्लेषं साधयति अथवा अप्राप्तत्वविशिष्टमेव नाम प्राप्तिपूर्वकम् अव्यवधानं भवति वा अथवा प्राप्तिं विनैव अव्यवधानं भवति इदानीं कथमस्ति सा एव अग्रे वक्तव्या अस्ति अप्राप्तयोः प्राप्तिः एव संयोगः इति विकल्पः सिद्धान्ते वक्तुं शक्यते परन्तु संयोग अनङ्गीकर्तॄणां मते कथं न तर्हि अनन्तरं अतः किं जातं तादृशी या प्राप्तिः वर्तते सा प्राप्तिः एव संयोगः इति तैः उक्तम् अप्राप्तयोः प्राप्तिः सा एव आन्तर्याभावसहिता सा प्राप्तिः एव संयोगः संयुक्तौ इति प्रत्ययविषयः स च संयोगः द्रव्यगुणकर्महेतुः इति उक्तं नाम द्रव्यहेतु न शुद्धस्यैव संयोगस्य अस्ति आन्तर्याभावप्रयोजिका या प्राप्तिः स्वीकृता खलु पूर्वपक्षिभिः सा प्राप्तिः एव संयोगः इत्यनेन उच्यते अस्माभिः संयोगः न स्वीक्रियते इति पूर्वपक्षिणः सिद्धान्तिमते तु संयोगः साधितः संयोगः कथं साध्यते इत्युक्ते आन्तर्याभावेन पर्याप्तम् इति पूर्वपक्षिणाम् आशयः परन्तु आन्तर्याभावप्रयोजिका अप्राप्तप्राप्तिः या वर्तते तादृशप्राप्तिरेव संयोगरूपा भवति अतः संयोगः अवश्यं स्वीकर्तव्यः इति सिद्धः संयोगः तदनन्तरं तद्भेदाः भेदः अपि अग्रे उच्यते पूर्वं कथमस्ति तस्य स्वभावः उच्यते सः द्रव्यगुणकर्महेतुः द्रव्यहेतुत्वं तस्य निरपेक्षस्य इति उक्तं स च द्रव्यारम्भे निरपेक्षः इति उक्तम् इत्यस्य एवं विवरणं कृतं भाष्यकारैः यदा द्रव्यं किञ्चित् आरम्भणीयं तदा चरमं कारणं संयोगः भवति संयोगः जातश्चेत् अग्रिमक्षणे द्रव्योत्पत्तिः अवश्यं भवति अन्यत् किञ्चित् कारणान्तरसापेक्षता नास्ति तदुत्तरवर्तिक्षणे कारणान्तरस्य उत्पत्तिः न भवति इति द्रव्यारम्भे तस्य निरपेक्षत्वं गुणारम्भे तु सापेक्षः इति उक्तं गुणारम्भे सापेक्षत्वञ्च तस्य तेजस्संयोगः यः रूपाद्युत्पादकः सः उष्णस्पर्शम् अपेक्ष्य रूपादीन् उत्पादयति इति उक्तम् परन्तु अत्र पुनः क्लेशस्य उष्णस्पर्शस्तु पूर्वमेव अग्नौ उत्पन्नः अस्ति तर्हि स्वानन्तरोत्पन्नगुणसापेक्षत्वं कथं वक्तव्यम् अतः किम् उक्तं तैः पाकजविषये एवं पाकजविषये पूर्वश्यामादिनाशविशिष्टः उष्णस्पर्शः स एव खलु पाकः उष्णस्पर्शोऽपि तत्र सहकारी वर्तते रूपादीनाम् उत्पत्तौ विजातीयतेजस्संयोगः नाम तादृशम् अस्ति केवलं उष्णस्पर्शोऽपि तत्र अपेक्षते स एव खलु विजातीयः नाम तादृश उष्णस्पर्शसहकृतः तेजस्संयोगः एव उत्पादकः न यत्र यत्र उष्णस्पर्श अधिकः तत्र पाके वैजात्यञ्जायते पाको न भवति औद्घट्यं नास्ति तादृश तेजसा पाकः न जायते कार्यवैजाच्यम् अनुसृत्य कारणवैजाच्यं कल्पनीयम् अतः तादृश
विशिष्ट उष्णस्पर्श सापेक्षः अयम् संयोगः रूपादिनाम् उत्पादकः इति गुणारम्भे तस्य सापेक्षत्वम् एवमेव कर्मारम्भेपि सापेक्षत्वम् यतः हस्त मुद्गर संयोगः केवलं जातश्चेत् सः मुद्गरे कर्म न उत्पादयति सः प्रयत्नम् अपेक्षते द्रव्यापेक्षां न वदन्ति वा भाष्यकारः द्रव्यापेक्षायां निरपेक्षः खलु गुणापेक्षः यदि गुणे संयोगः सापेक्षत्वं मात्रं तत्र द्रव्यं वा गुणो वा इति विशिष्य नोक्तं किञ्चित् सापेक्षः एवमेव प्रकृते क्रियारम्भे सः प्रयत्नविशेषम् अपेक्षते स्पर्श सापेक्षत्वं वदन्ति खलु तद्वत् द्रव्यान्तरापेक्षा तु वर्तते खलु द्रव्यमन्तर्भावी एव खलु न द्रव्योत्तरं खलु तेजस्संयोगः जातः विद्यमाने द्रव्ये संयोगवशात् रूपान्तरं जायते परन्तु द्रव्यस्य समवायिकारणत्वं गुणादीन् प्रति अङ्गीकृतम् द्रव्यस्थले तत्र साक्षात् संयोगानन्तरं द्रव्योत्पत्तिर्भवति इति उक्तं गुणस्थले तु तथा नास्ति इति उक्तं खलु संयोगजसंयोगस्थले तत्र संयोगः समानन्तरमेव संयोगजसंयोगो जायते खलु संयोगः संयोग तत्र द्रव्यस्थले गुणस्थले च कः भेदः इति प्रदर्शितं तैः संयोगसमनन्तरमेव द्रव्योत्पत्तिः यथा कपालद्वयसंयोगात् अनन्तरं साक्षादेव घटोत्पत्तिः गुणस्थले तु तथा नास्ति कुतः न संयोगसंयोगस्थले पृच्छ संयोगसंयोगे संयोगः असमवायकारणमेव भवति खलु तत्र तादृशस्थले साक्षादेव संयोगानन्तरं समनन्तरमेव संयोगजसंयोगः क्वचित् सापेक्षोपि भवति इति परन्तु भेदः तैः तथा प्रदर्शितः द्रव्यस्थले उच्यते तर्हि कथं वक्तव्यं द्रव्यारम्भे निरपेक्ष एव गुणाद्यारम्भे तु सापेक्षोऽपि सापेक्षोऽपि एवं विभागः वक्तव्यः एवं तत्र वर्णनं कर्तव्यम् एवं कर्मारम्भेपि तस्य सापेक्षता वक्तव्या हस्तामुद्गरसंयोगः वर्तते सः संयोगः यावता प्रयत्नः न जायते तावता क्रियाम् उत्पादयति अतः प्रयत्नरूपगुण अपेक्षत्वम् अस्ति सापेक्षत्वं वर्तते अतः उद्धरणं वा यत्किमपि यद्यत् कर्म तत्र उत्पादनीयं तस्य कृते पूर्वं प्रयत्नः कश्चित् अपेक्षते एव अतः प्रयत्न दैविध्यम् उक्तम् कर्मणः भाष्ये दैविध्यम् उक्तम् एकं सप्रत्ययम् एकम् असत्प्रत्ययं नाम तत्र सत्प्रत्ययं नाम प्रयत्नजन्यम् एकम् अप्रयत्नजन्यं तर्हि यत्र अप्रयत्नजन्यकर्मणः उत्पत्तिरपि संयोगादेव स्वीकृतः तर्हि प्रयत्नसापेक्षत्वं यत्र उच्यते तत् सर्वत्र न उक्तं खलु न सार्वत्रिकं सापेक्षोऽपि इति उक्तम् अपि कारणेन निरपेक्षस्यापि समुच्चयः अस्ति निरपेक्षस्य भवतु प्रयत्नसापेक्षमेव इदानीं किम् उच्यते संयोगेन यदा कर्म उत्पादनीयं तदा तु प्रयत्नः अपेक्षते इति उक्तं खलु अस्मिन् नियमे व्यभिचारः अतः किं वक्तव्यं तत्र यत्र शरीरसम्बन्धः वर्तते शरीरसंयुक्ते द्रव्ये यदि काचित् क्रिया उत्पादनीया चेत् प्रयत्नसापेक्षता वर्तते अतः इदानीं दोषः नास्ति तस्मात् क्वचित् संयोगः सापेक्षः क्वचित् निरपेक्षोऽपि निरपेक्षः निरपेक्ष एव इति इदानीं न सः संयोगः किञ्चित् विजातीयः अस्ति तस्य विषये वदामि अग्रे यथा आगच्छति तथा वदामि एवम् इदानीम् एतदुत्तरं तस्य विभागः उच्यते स च त्रिविधः अन्यतरकर्मजः उभयकर्मजः संयोगजश्च इति अन्यतरकर्मजः इत्यस्य इदानीं मूले एवं विवरणं कृतम् निष्क्रियस्य क्रियावता सह यः संयोगः सः अन्यतरकर्मजः इति अस्य सुलभम् उदाहरणमस्ति मूर्तविभुसंयोगः मूर्तक्रियया जायते सः अन्यतरकर्मजः परन्तु तत्र उपरि काचित् शङ्का भवति कश्चन मनुष्यः चलति तत् पृष्ठतः कश्चन धावति तर्हि तयोः एकस्मिन् क्षणे संयोगः जायते सः अन्यतरकर्मजः एव तत्र निष्क्रियस्य क्रियावता सह संयोगः न जातः खलु तर्हि कथम् एवं भवता वक्तुं शक्यते अतः तत्र निष्क्रियस्य इत्यत्र क्रियाशब्देन तत् संयोगव्यक्ति
ಕಾರಣತ್ವ ಭಾವಗತಿ ಕ್ರಿಯಾ ಇವ ಗ್ರಾಹ್ಯ, ಅಕಾರಣಿ ಕ್ರಿಯಾ ಇವ ಗ್ರಾಹ್ಯ. ತಾದೃಶ ಕ್ರಿಯಾಶೂನ್ಯಸ್ಯ ಕ್ರಿಯಾವತಾಯ ಸಂಯೋಗ ಸಹ ಅನಿದ್ರ ಕರ್ಮಜಃ. ಇದು ತತ್ಸಂಯೋಗಜನಕ ಕ್ರಿಯಾನಾಶ್ರಯತ್ವೇ ಸತಿ. ತತ್ಸಂಯೋಗಜನಕ ಕ್ರಿಯಾನಾಶ್ರಯತ್ವೇ ಸತಿ. ತತ್ಸಂಯೋಗಜನಕ ಕ್ರಿಯಾನಾಶ್ರಯತ್ವೇ ಸತಿ. ಅಪರಃ ಉಭಯ ಕರ್ಮಜ ಇದೆ. ತಸ್ಮಾತ್ ತದಪೇಕ್ಷೆಯಾ ಪರಸ್ಪರಸ್ಮಾನ್ ಮೇಷಾವಪಸರತಃ ಇತಿ ಯೋಗ್ಯ ದೃಷ್ಟಾಂತ. ಮೇಷಾಂತರ ಕ್ರಿಯಾಪೇಕ್ಷಂ ಅವಧಿತ್ವಂ ಪೃಥಕ್ ಪೃಥಕ್, ಮೇಷಯೋ ಸ್ವಕ್ರಿಯಾಪೇಕ್ಷಂ ಕರ್ತೃತ್ವಂಚ ಪೃಥಕ್ ಪೃಥಕ್. ಧಾವತೋಶ್ವಾತ್ ಪತತಿ ಧಾವತೋಶ್ವಾತ್ ಪತತಿ ಉಭಯಶ್ವಾತ್ ಪತತಿ. ಪತನಕ್ರಿಯಾ ಭಿನ್ನ, ಏಕಾ ಕ್ರಿಯಾ ಪತನಕ್ರಿಯೆ ಇವ, ಪರಂತು ಕುಡ್ಯಾತ್ ಪತತಃ ಅಶ್ವಾತ್ ಪತತಿ. ಕುಡ್ಯ ಪತ ಕುಡ್ಯ ಪುರುಷಯೋಹ ವಿಭಾಗ ಕಷ್ಟ ಅಷ್ಟು. ಪ್ರಕೃತಿ ಉಪಯೋಗಿನ ಹೋತ್ ಸಂದರ್ಭವಶಾತ್. ಉಭಯಕರ್ಮಜ ಸಂಯೋಗ ಮೇಷಯೋ ಮಲ್ಲಯೋ ಯಹ ಸಂಯೋಗ ಸಹ ಉಭಯಕರ್ಮಜ. ಸಂಯೋಗಜ ಸಂಯೋಗ ಕಾರಣಕಾರಣ ಸಂಯೋಗ ಜಾಯಮಾನ ಕಾರ್ಯಕಾರ್ಯ ಸಂಯೋಗ. ತತ್ರ ಇದಾನಿಂ ಕಿಂಚಿತ್ ವೈಲಕ್ಷಣ್ಯಂ ವರ್ತತೆ. ಕಾರಣೇಪಿ ಕಿಂಚಿತ್ ವೈಜಾತ್ಯಂ ಭವತಿ, ಕಾರ್ಯೇಪಿ ಕಿಂಚಿತ್ ವೈಜಾತ್ಯಂ ಭವತಿ. ತತ್ರ ಕಾರಣೇ ವೈಜಾತ್ಯಂ ಏವಂ ಭವತಿ. ಸಂಯೋಗಜ ಇತ್ಯತ್ರ ಜನಕ ಸಂಯೋಗ ಕದಾಚಿತ್ ಏಕಃ ಕದಾಚಿತ್ ದ್ವೌ ಸಂಯೋಗೌ ಕದಾಚಿತ್ ಬಹವಃ ಸಂಯೋಗಃ. ಸರ್ವೈಃ ಏಕಃ ಸಂಯೋಗಃ ಜಾಯತೆ. ತತ್ರ ಏಕ ಕಾರಣ ಕಾರಣಕಾರಣ ಸಂಯೋಗಾತ್ ಏಕಃ ಕಾರ್ಯಕಾರ್ಯ ಸಂಯೋಗಃ ಯಥಾ. ತತ್ರ ಪ್ರಸಿದ್ಧಂ ಉದಾಹರಣಂ ವೀರಣ ತಂತು ಸಂಯೋಗ ಕಶ್ಚಿತ್ ವರ್ತತೆ. ತಾದೃಶ ಸಂಯುಕ್ತ ತಂತು ಅನ್ಯೇನ ತಂತುನಾ ಸಹ ಸಂಯುಕ್ತ ತೇನ ಕಿಂಚಿತ್ ದ್ವಿತಂತುಕಂ ಉತ್ಪನ್ನಂ. ತಸ್ಯ ದ್ವಿತಂತುಕಸ್ಯ ಏವಂ ವೀರಣಸ್ಯ ಯಃ ಸಂಯೋಗ. ವೀರಣಸ್ಯ ತರ್ಹಿ ತತ್ರ ಜಾಯಮಾನಃ ಯಃ ತಂತುಕಸ್ಯ ತೆಲುಗು ಭಾಷಾಯಾಂ ತು ಖಂಡೇ ಇತಿ ವದಂತಿ ತೇನ ಸಾಮೀಪ್ಯಂ ಸಂಪಾದಯತಿ. ತರ್ಹಿ ತತ್ರ ಜಾಯಮಾನಃ ಯಃ ತಾದೃಶಸ್ಯ ಕಿಂ ದ್ವಿತಂತುಕಸ್ಯ ದ್ರವ್ಯಸ್ಯ ಏವಂ ವೀರಣಸ್ಯ ಸಂಯೋಗಃ ಸಹ ಏಕ ಸಂಯೋಗಜನ್ಯಃ. ಯತಃ ವೀರಣಂ ಏಕೇನ ತಂತುನಾ ಏವ ಸಂಯುಕ್ತಮಸ್ತಿ, ಅಪರ ತಂತುನಾ ಸಹ ತಸ್ಯ ಸಂಯೋಗಃ ನಾಸ್ತಿ. ಅತಃ ಏಕ ಸಂಯೋಗಜನ್ಯಃ ಅಯಂ ಸಂಯೋಗಜಃ ಸಂಯೋಗಃ. ಸಂಯೋಗದ್ವಯಜನ್ಯಃ ಅಪಿ ಸಂಯೋಗಃ ಯಥಾ ಕಪಾಲ ಆಕಾಶ ಸಂಯೋಗೇನ ಜಾಯಮಾನಃ ಘಟಾಕಾಶ ಸಂಯೋಗಃ ಇತಿ ಉಕ್ತಂ. ಅತ್ರ ಇದಾನಿಂ ಸ್ಥೂಲರೀತ್ಯಾ ಸರ್ವಸ್ಮಿನ್ನಪಿ ಘಟೇ ಏಕೈವ ಆಕಾಶ ಸಂಯೋಗಃ ವರ್ತತೆ ಸಕಲ ದೇಶಾವಚ್ಛೇದೇನ. ಸಹ ಏಕೈವ ಆಕಾಶ ಸಂಯೋಗಃ ದ್ವಾಭ್ಯಾಂ ಕಪಾಲ ಆಕಾಶ ಸಂಯೋಗಾಭ್ಯಾಂ ಜಾಯತೆ. ಯತಃ ಯತಃ ಸಹ ಸಂಯೋಗಃ ಕ್ರಿಯಾಜನ್ಯಃ ಇತಿ ವಕ್ತುಂ ನ ಶಕ್ಯತೆ, ದ್ವಿತೀಯ ಕ್ಷಣೇವ ಜಾಯತೆ. ಅತಃ ಕಸ್ಮಿನ್ನಪಿ ಆಶ್ರಯೇ ಕ್ರಿಯಾ ನಾಸ್ತಿ, ತಸ್ಮಾತ್ ಸಂಯೋಗಃ ಏವ ಕಶ್ಚಿತ್ ಕಾರಣಂ ಇತಿ ವಕ್ತವ್ಯಂ. ಸಂಯೋಗಶ್ಚ ಉಭಯತ್ರಾಪಿ ಸಮವಾಯಿ ಕಾರಣೇಷು ವರ್ತತೆ. ಏಕಸ್ಮಿನ್ ಕಪಾಲೇಪಿ ಆಕಾಶ ಸಂಯೋಗಃ ಅಸ್ತಿ, ಅಪರ ಕಪಾಲೇಪಿ ಆಕಾಶ ಸಂಯೋಗಃ ವರ್ತತೆ. ಅತಃ ದ್ವಾಭ್ಯಾಂ ಕಪಾಲ ಆಕಾಶ ಸಂಯೋಗಾಭ್ಯಾಂ ಏಕಃ ಕಾರ್ಯಕಾರ್ಯ ಸಂಯೋಗಃ ಉತ್ಪದ್ಯತೆ ಇತಿ ದ್ವಾಭ್ಯಾಂ ಸಂಯೋಗಾಭ್ಯಾಂ ಏಕಸ್ಯ ಸಂಯೋಗಸ್ಯ ಉತ್ಪತ್ತಿಃ. ಏವಮೇವ ಬಹುಭಿಃ ಸಂಯೋಗೈಃ ಏಕಃ ಸಂಯೋಗಃ ಜಾಯತೆ. ತತ್ರ ಉದಾಹರಣಂ ತುರಿ ತಂತು ಸಂಯೋಗೈಃ ಏಕಃ ತುರಿಪಟ ಸಂಯೋಗಃ. ಅಚಾರ್ಯ ದ್ವಿತೀಯ ಸ್ಥಳೆ ಘಟೋತ್ಪತ್ತಿರ್ ಜಾತ ಆಗಿಲ್ಲ, ಘಟೋತ್ಪತ್ತಿಯನ್ನು ಸಮನಂತರಂ ಕಂ ಸಂಯೋಗಂ ಬುದ್ಧೋ ನಿಧಾಯ ಇದಾನಿಂ ಭವತಾ ವ್ಯವಹೃತಂ ಅಯಂ ವಿಭಾಗ. ಘಟೋತ್ಪತ್ತೇ ಅಗ್ರಿಮಕ್ಷಣೆಯ ಘಟಸ್ಯ ಆಕಾಶಸ್ಯ ಚ ಸಂಯೋಗಃ ಭವತಿ, ಸಹ ಸಂಯೋಗಜ ಸಂಯೋಗಃ. ಜನಕ ಸಂಯೋಗಃ ಕಃ ಇತಿ ಚೇತ್ ಜನಕ ಸಂಯೋಗಃ ಘಟಾಕಾಶ ಸಂಯೋಗ ಕಾಲೆ ಕಪಾಲಾಕಾಶ ಸಂಯೋಗ ಅಸ್ತಿ ನಮ ಅಸ್ತಿ, ಪರಂತಹಿ ಏಕಸ್ಮಿನ್ನೇವ ಆಕಾಶೆ ಉಭಯ ಮೂರ್ತಯೋಃ ಯುಗಪತ್ ಸಂಯೋಗ ಕಥಂ. ಘಟೋಪಿ ಮೂರ್ತ ಪದಾರ್ಥ ಯದ್ದಾಶಾವಚ್ಛೇದನ ಸಂಬದ್ಧ ತದ್ದೇಶಾವಚ್ಛೇದೇನೇವ ತದ್ಭಿನ್ನ ಕಪಾಲಸ್ಯಾಪಿ ಸಂಯೋಗಃ ವರ್ತತೆ ಏಕಸ್ಮಿನ್ನೇವ ಸ್ಥಳೆ ಉಭೌ ಉಪವಿಷ್ಟೌ. ತತ್ರ ಇದಾನಿಂ ಮಯಾ ಕಿಂಚಿತ್ ಚಿಂತಿತಮಸ್ತಿ. ತತ್ರ ಕಿಂ ಭವತಿ ಕಯೋಃ ಸಂಯೋಗಯೋಃ ಪರಸ್ಪರಂ ವಿರೋಧಿತಾ ಇತ್ಯುಕ್ತೋ ಯಯೋಃ ಸಂಯೋಗಯೋಃ ಆಶ್ರಯೌ ಸಾವಯವೌ.
तयोरेव संयोगः संयोगः अपरत् सजातीय संयोगस्य विरोधी आकाशः निरवयोः निरवयोः वा सावयोः वा यदि आकाशे कश्चन वर्तते मूर्तपदार्थः तस्मिन्नेव आकाशे मूर्तपदार्थान्तरं नैव भवितुमर्हति निरवयवैव आकाशे हस्तसंयोगः अत्र वर्तते एतच्चैषावच्छेदेनैव मूर्तान्तरसंयोगः भवेद्वा न तत्रापि कस्य मूर्तस्य संयोगः न स्यात् यत् तदसमवेतं तस्यैव मूर्तस्य संयोगः न स्यात् इदानीं प्रकृते इदानीम् आकाशे कश्चित् खगः वर्तते तर्हि तस्य पादः यस्मिन् आकाशे संयुक्तः अस्ति तस्मिन् आकाशे पादसमवेतखगातिरिक्तस्य संयोगः न भवति अन्यमूर्तेपि समवेतत्वम् असमवेतत्वं प्रयोजयति संयोगदाभावः प्रयोजकः यः खगः आकाशे चलति तस्मिन् देशे खगस्य पादौ संयुक्तौ स्तः तस्मिन्नेव देशे भवता उच्यते खगोऽपि संयुक्तः तत्समवेतत्वमेव प्रश्नः एकस्मिन्नेव प्रदेशे मूर्तद्वयं समवेतमपि परस्परसमवेतमपि अवयवाविनोः अभेदपक्षे युज्यते पाद एव खगः इति समीचीनं पादः अन्यः खगः अन्यः पादसंयोगोऽप्यस्ति उच्यते खलु अवयवावयविभाव अनापन्नयोः मूर्तयोः समानदेशतः विरोधः तदेव मूर्तद्वयं नास्ति इत्यर्थः तस्य अर्थः अवयव अवयविभाव अनापन्नयोः इत्यस्य मूर्तद्वयं नास्ति इत्यर्थः पृथक् मूर्तद्वयं नास्ति इति अस्माकं प्रक्रियया तथा न वक्तव्यं पृथक् मूर्तद्वयं नास्ति इति नास्ति नास्ति अवयवैभावेक्षो न भवति एताम् अवयव अवयविभाव अनापन्न इत्यस्मिन् स्थाने पृथक् इति योजितं तावदेव अस्माकं प्रक्रियाम् अनालोच्य भवन्तः तथा वदन्ति अस्माभिः भेदः अन्यः पृथक्त्वम् अन्यत् तदेव पृथक्त्वं नास्माभिः एकस्मिन् आकाशे पदार्थद्वयस्य एककाले संयोगः कथं किञ्चित् वैलक्षण्यम् अस्ति पदार्थे तावदेव तावत् पदार्थविलक्षण्यसाधनेन एकप्रदेशे मूर्तद्वयस्य संयोगः नैव वारितः भवति तत्तु विरुद्धमेव एकस्मिन् काले अयं नियमः नैव अङ्गीक्रियते अस्माभिः एकस्मिन् प्रदेशे मूर्तद्वयस्य घटपटयोः विरोधं दृष्ट्वा वैशेषिकं मतं वदामि मूर्तयोः मूर्तयोः समानदेशतः विरोधः इति कं सम्बन्धमादाय इत्यत्रापि किञ्चित् चिन्तनीयम् कथमस्ति संयोगेन मूर्तयोः समानदेशता विरोधः एव नास्ति समवायेपि विशेषः अस्ति तदपि वैशेषिकैः उच्यते किम् उच्यते तैः तैः विशेषः उक्तः एवं तन्तूनां पटारम्भकत्वं खण्डपटद्वारा इति उक्तम् अतः किं जातम् एकस्मिन् दशतन्तूनां समुदाये आहत्य नवद्रव्याणि तिष्ठन्ति वैशेषिकाणां मते एवमपि अस्ति अतः किं जातं मूर्तानां समानदेशता विरोधः इति नियमः समवायस्थलेपि विचरति अतः तत्रापि किम् इदं कर्तव्यं सङ्कोचः कर्तव्यःरिक्त अवयव समवेतयोः मूर्तयोः समानदेशता विरोधः अन्यूनातिरिक्तत्वं मास्तु केषाञ्चित् न्यूनं केषाञ्चित् अधिकम् अनारम्भकत्वं दातव्यं आरम्भकत्वभाव अनापन्नयोः इति दातव्यम् इति अतः मूर्तयोः समानदेशता विरोधः इति यथाशुधः नियमः न स्वीकर्तव्यः तस्मात् पृथगाश्रयाश्रितत्वं पृथगाश्रितत्वं नास्ति तयोः अवयवाभविनोः अतः यद्देशे आकाशे कपालसंयोगः जातः तद्देशे एव घटसंयोगः जायते स च कपालसंयोगेन उत्पद्यते स च कपालसंयोगः न एकः किन्तु द्वौ संयोगौ अतः संयोगद्वयजन्यः अयम् एकः संयोगज संयोगः तृतीयः बहु संयोगजन्यः एकः यथा तुरीपट तुरीतन्तुसंयोगात् पट किं तुरीपटसंयोगः जायते
तत्र तुरी तंतु संयोगः प्रत्येकं तंतौ अन्यः अन्यः जायते बहुभिः तुरी तंतु संयोगैः एकः तुरीपट संयोगः उत्पद्यते अत्र एक अर्थ समवायः घटते तस्मात् सर्वेषां संयोगानां असमवाय सर्वेषां संयोगानां कारणत्वं स्वीक्रियते असमवाय कारणत्वमेव स्वीक्रियते अयं जातः कारणे विशेषः इदानीं कार्येऽपि कश्चित् विशेषः वर्तते यथा कारणे वैविध्यम् एवमेव एकस्मादेव संयोगात् संयोगद्वयमपि जायते तस्य इदानीम् उदाहरणं समीचीनमस्ति एकः पार्थिवपरमाणुः एवम् एकः जलपरमाणुः एतयोः संयोगः वर्तते तत्र पार्थिवपरमाणुना सह अन्यः पार्थिवपरमाणुः संयुक्तः जलपरमाणुना सह अन्यः जलपरमाणुः संयुक्तः एकस्मिन्नेव काले तर्हि द्वाभ्यां संयोगाभ्याम् अग्रिमक्षणे जणुकद्वयम् उत्पद्यते एकं पार्थिवं जणुकम् एकं जलीयं जणुकम् तर्हि तयोः द्वेणुकयोः परस्पर अवयवैस्सह संयोगः जायते नाम पार्थिवद्वेणुकस्य एवं जलीयपरमाणोः यः संयोगः सः संयोगः संयोगजः जातः जलीयपरमाणोः पार्थिवद्वेणुकेन सह सम्बन्धः संयोगः परन्तु परमाणुसंयोगः निच्छिद्रः इत्यङ्गीक्रियते परमाणुद्वयसंयोगः यः अस्ति परमाणोः निरवयवत्वात् निच्छिद्रसंयोगः परमाणुद्वय अत एव द्वयोरेव परमाणोः संयोगाङ्गीकृतः त्रिविः परमाणुसंयोगो न भवति त्रयाणां परमाणु त्रयाणां परमाणूनां संयोगः नैयायिके राङ्गीकृतः एवञ्च यदि पार्थिवश्वेतां निश्चित् नैव नैयायिक नाम अवैशेषिकाः अत्र उक्तवान् एवञ्च परमाणुद्वयसंयोगः इच्छिद्रः तर्हि परमाण्वन्तरं करं कथम् अनेन परमाणुना युज्येत त्रयाणां परमाणूनां संयोगः भागे सत्येव सम्भवति तत्र इदानीं किं पृथिवीनिरूपणावसरे एवमेव शङ्कां कृत्वा तत्र कन्दलीकारेण स्पष्टतया उक्तं देशसापेक्षत्वं संयोगस्य नास्ति देशः कुत्र अपेक्षते यत्र समवेतः पदार्थः संयुज्यते तत्रैव देशसापेक्षः संयोगः असमवेतः यदि कश्चित् संयुज्यते प्रकृते परमाणुः अस्ति अत एव तत्र कन्दलीकारेण एकस्मिन् एव काले एकस्मिन् परमाणु षट् परमाणुसंयोगः भवन्ति इष्टापत्तिः इति उक्तं पृथिवीनिरूपणे एवं स्पष्टतया पङ्क्तौ उक्तमस्ति उक्तं कथं कथं योजनीयं तद् कथं योजनीयं अनेकैः सह संयोगः समवेतेन समवेतस्थले सः नियमः अङ्गीकर्तव्यः समवेतद्रव्याणां देशसापेक्षत्वं प्रतिपादितं तैः समवेतानामेव तथा न स्वीक्रियते ते एवम् अभिप्रेयम् आचार्य तेषां पक्षः एवमस्ति भवतां काचन प्रक्रिया अस्ति अस्यां प्रक्रियायाम् इदं न ऐन्द्रियकम् परमाणुसंयोगः अतीन्द्रियः अनुपवत्या सर्वमपि कल्पनीयं द्वयोः परमाणोः संयोगेन एकं द्रणुकम् उत्पद्यते अपरस्य तथाविधस्य द्रणुकस्य ते पूर्वेण सह संयोगे त्रयाणां द्रणुकं जायते इयं प्रक्रिया अत् प्रथमतः एकस्य परमाणोः अपरेण परमाणुना संयोगः अङ्गीकृतः अस्ति सम्यगस्ति पुनः तस्य एवं विधा आरब्धयोः द्वयोः द्रणुकयोः त्रयाणां वा द्रणुकानां संयोगेन त्रणुकम् इति प्रक्रियायां कुत्रचित् परमाणौ द्रव्यान्तरसंयोगापेक्षा अस्ति वा नास्ति तर्हि देशसापेक्षता या संयोगस्य गृहीता सः परमाणु अपि किमर्थं त्यक्तव्या इति मन्यन्ते श्रीशास्त्रीवादे सर्वत्र देशसापेक्षसंयोगः सर्वत्र इदानीं परमाणोः संयोगः भवतु किञ्चित् अयमपि विशेषः भाष्यकारेण वा येन केनापि उक्तं चेदपि इदं युक्तिबलसिद्धमस्ति न तु साक्षात् क्रियते साक्षात्कारस्तु कथं दृष्टः इत्युक्तौ देशसापेक्षः परमाण्वा प्रक्रियायां द्रणुकम् उत्पादनीयं चेत् उपबन्धं द्रणुकम् उत्पादनीयं चेत् उपबन्धं तर्हि षण्णां परमाणूनां संयोगसाधनाय पूर्वं भवता कथं प्रक्रिया उक्ता एकः जलीयः परमाणुः अपरः पार्थिवपरमाणुः अनयोः पूर्वं संयोगः दर्शितः पुनः एकस्य पृथिवीसंयोगः परमाणुसंयोगः यस्या प्रक्रियायाः अपेक्षा नास्ति एकं परमाणुम् आकाशसंयुक्तं स्वीकृत्य
ತೇನ ಸಹ ಪಾರ್ಥಿವ ಪರಮಾಣ್ವಂತರ ಸಂಯೋಗೇಣ ಲಡುಕಂ ಉತ್ಪಾದಯಿತು ಕಿಮರ್ಥಂ ಅನ್ಯತ್ರ ಗೃಹೀತಂ ನಿಯಮಂ ಏವಂ ಪ್ರಕ್ರಿಯೆ ಯದಿ ನ ಸ್ವೀಕ್ರಿಯತೆ ತರ್ಹಿ ಪಾಕಃ ಉಪಪಾದಯಿತುಂ ನ ಶಕ್ಯತೆ ಯಥಾ ಪಾಕಃ ಉಪಪಾದನೀಯಶ್ಚೇತ್ ಪಿಲುಪಾಕವಾದಿನಾಂ ಏತೈಃ ಪರಮಾಣು ಅಪರ ಪರಮಾಣು ಸಂಯುಕ್ತೇ ಪರಮಾಣು ತೇಜಸ್ಸಂಯೋಗಃ ಕಥಂ ಉಪಪಾದನೀಯಃ ತೇನ ವಿನಾ ಪರಮಾಣು ಕ್ರಿಯಾ ಇತ್ಯಾದಿ ಪ್ರಕ್ರಿಯಾ ಇವ ಉಪಪಾದಯಿತುಂ ನ ಶಕ್ಯತೆ ಅತಃ ವೈಶೇಷಿಕೈಃ ಕಿಂ ಕೃತಂ ಪರಮಾಣು ಸಂಯೋಗೇನ ದ್ವಿಣುಕಂ ತ್ರಿಭಿ ದ್ವಿಣುಕೈಃ ತ್ರಿಣುಕಂ ಇತಿ ಪ್ರಕ್ರಿಯಾ ನ ಸಾರ್ವತ್ರಿಕೀ ಇತಿ ಉಕ್ತಂ ಯಥಾ ದರ್ಶನಂ ವ್ಯವಸ್ಥಾಪನಾತ್ ಇತಿ ವಾಕ್ಯಂ ವರ್ತತೆ ಅತಃ ಕಿಂ ಜಾತಂ ಅಸ್ಮದಾದಿ ಶರೀರಸ್ಥಳೇ ಸಾ ಪ್ರಕ್ರಿಯಾ ಸ್ವೀಕರ್ತುಂ ಶಕ್ಯತೆ ಆಚಾರ್ಯ ಅನೇನ ತ್ರಯಾಣಾಂ ಪರಮಾಣೂನಾಂ ಸಂಯೋಗಃ ಕಿಮರ್ಥಂ ಅವಶ್ಯಕೋ ಭವತಿ ಪಾಕ ಪ್ರಕ್ರಿಯಾರ್ಥಂ ಇದಾನೀಂ ಕಥಂ ಅಸ್ತಿ ಪರಮಾಣು ದ್ವಯ ಸಂಯೋಗಃ ಪೂರ್ವಮೇವ ಅಸ್ತಿ ನೈವ ಪರಮಾಣು ಸಂಯೋಗಃ ಭಗ್ನಃ ಕಥಂ ಭಗ್ನಃ ಸಹ ಭಗ್ನಃ ಭಗ್ನಃ ಕಥಂ ದ್ವಿಣುಕೆ ಅಭಿಘಾತ ಸಂಯೋಗೋ ಜಾತಃ ಅಗ್ನಿನ ಅಗ್ನಿನ ತೇನ ಪರಮಾಣು ಕ್ರಿಯಾ ಜಾತ ಕಥಂ ಜಾತ ಅನ್ಯತ್ರ ಜಾತಃ ಸಂಯೋಗಃ ಪರಮಾಣು ಕಥಂ ಕ್ರಿಯಾಂ ಉತ್ಪಾದಯತೆ ಕ್ರಿಯಾಂ ಪ್ರತಿ ಸಂಯೋಗಃ ಅಸಂಭವಾಯಿ ಕಾರಣಂ ಪರಮಾಣೋ ಏವ ತೇಜಸ್ ಸಂಯೋಗಃ ನತು ಅನ್ಯತ್ರ ನತು ಪಿಲು ಪಾಕವಾದಿನಃ ಖಲು ವೈಶೇಷಿಕಃ ಇತ್ಯಾ ಚಿಂತೆ ಅತಃ ಪರಮಾಣೋ ಏವ ಪಾಕಃ ಸ್ವೀಕರ್ತವ್ಯ ಚೇತ್ ಪರಮಾಣೋ ಏವ ತೇಜಸ್ ಸಂಯೋಗಃ ಅಪೇಕ್ಷತೆ ಅರೆ ಅಪರ ಪರಮಾಣು ಸಂಯುಕ್ತಶ್ಚೇತ್ ಏವಂ ಪ್ರಕ್ರಿಯಾಯಾಂ ಸಹ ತೇಜಸ್ ಸಂಯೋಗಃ ಉಪಪಾದಯಿತುಂ ನ ಶಕ್ಯತೆ ಪರಮಾಣೋ ತೇಜಸ್ ಸಂಯೋಗಃ ಅಸ್ತಿ ನ ಸಹ ಪ್ರತಿಪತ್ತಿಃ ಪೂರ್ವಂ ಪ್ರತಿಪತ್ತಿ ತತ್ರೈವ ಅನುಪಪತ್ತಿಃ ಜಾತಃ ಖಲು ಇದಾನೀಂ ಶೇತಾಂ ಏಕಃ ಪರಮಾಣು ಅಸ್ತಿ ತತ್ರ ತೇಜಸ್ ಸಂಯೋಗೋ ಜಾತಃ ಪಾಕೋ ಜಾತಃ ಇದಾನೀಂ ಪರಮಾಣು ಅವಸ್ಥಾಂ ಕಥಂ ಗತಃ ಘಟಃ ಇತಿ ಕಿಲ ಜಿಜ್ಞಾಸಾ ತ್ವಣುಕ ನಾಶಾರ್ಥಂ ಪರಮಾಣು ಕ್ರಿಯಾ ಅಪೇಕ್ಷಿತ ಕ್ರಿಯೆಯ ಪರಮಾಣು ದ್ವಯ ವಿಭಾಗಃ ಇತಿ ಅಭಿಘಾತ ಸಂಯೋಗೇನ ಪರಮಾಣು ಜಣುಕೆ ಅಭಿಘಾತ ಸಂಯೋಗೇನ ತದವಯವೇ ಕ್ರಿಯಾ ಉತ್ಪನ್ನ ಯಥ ಅವಯವ ಸಂಯೋಗೇನ ಅವಯವ ಸಂಯೋಗ ಸ್ವೀಕ್ರಿಯತೆ ಕಿಲ ಅವಯವಿ ಕ್ರಿಯಾ ವೈಲಕ್ಷಣ್ಯಮಸ್ತಿ ಅವಯವ ಯೇನ ಸಹ ಸಂಯುಕ್ತ ತೇನ ಸಹ ಸಂಯೋಗ ಸ್ವೀಕ್ರಿಯತೆ ಏಕಾರ್ಥ ಸಮವಾಯ ತಮ್ಮ ಅಂತರ್ಭಾವ್ಯ ಅಸ್ತಿ ತಥೈವ ಅಭಿಘಾತ ಸಂಯೋಗಃ ದ್ವಿಣುಕೇನ ಜಾತಃ ಸ ಸಂಯೋಗಃ ಪರಂಪರಯಾ ಪರಮಾಣೌ ಅಸ್ತಿ ತೇನ ಕ್ರಿಯಾ ಉತ್ಪನ್ನ ತರ್ಹಿ ಕ್ರಿಯಾಂ ಪ್ರತಿ ಅಸಮವಾಯಿ ಕಾರಣತ್ವಂ ಸಂಯೋಗಸ್ಯ ಕಥಂ ಇತಿ ಉಪಪಾದಯಂತು ಅಸಮವಾಯಿ ಕಾರಣ ಪರಿಷ್ಕಾರೇ ಕುತ್ರಾಪಿ ಕುತ್ರಾಪಿ ಸಾಶ್ರಯ ಸಮವಾಯಿತ್ವಂ ನಾಸ್ತಿ ಅತಃ ಅಸಮವಾಯಿ ಕಾರಣತ್ವಂ ವಕ್ತುಂ ನ ಶಕ್ಯತೆ ಸ್ವಾಶ್ರಯ ಸಮವಾಯಿತ್ವಂ ಸಂಬಂಧ ನಾಸ್ತಿ ಖಲು ಅತಃ ಏತೈಃ ಅತಃ ಯಃ ಕಿಂ ದೇಶ ಸಾಪೇಕ್ಷತ್ವಂ ಯದುಕ್ತಂ ತತ್ಸರ್ವಂ ಸಮವೇತ ಸ್ಥಳೇವ ಏತೈಃ ಸ್ವೀಕ್ರಿಯತೆ ತರ್ಹಿ ವ್ಯಾಪ್ಯ ಸಂಯೋಗಸ್ಯಾತ್ ಪರಮಾಣು ದ್ವಯ ಸಂಯೋಗ ಇಷ್ಟಾಪತ್ತಿಃ ಪೂರ್ವಂ ಘಟೆ ಆಕಾಶ ಸಂಯೋಗ ವ್ಯಾಪ್ಯ ವೃತ್ತಿ ವ್ಯಾಪ್ಯವೃತ್ತಿತ್ವಂ ಸ್ವ ಸಮಾನ ದೇಶ ಕಾಲತ್ವಂ ದೇಶ ಪರಮಾಣು ನಾಸ್ತಿ ಅತಃ ಪರಮಾಣು ಸಂಯೋಗ ವ್ಯಾಪ್ಯ ವೃತ್ತಿ ಜಾಯತೆ ಇಷ್ಟಾಪತ್ತಿ ಅಸ್ತಿ ಪ್ರಕೃತ ಸ್ಥಳೇ ಇದಾನೀಂ ತಾದೃಶ ಪಾರ್ಥಿವ ಜಲ ಪರಮಾಣು ಸಂಯೋಗೇನ ಅಗ್ರೆ ಅಗ್ರಿಮಕ್ಷಣೆ ದ್ವಿಣುಕೋತ್ಪತ್ತೌ ಜಾತಾಯಾಂ ದ್ವಿಣುಕಸ್ಯ ಪಾರ್ಥಿವ ದ್ವಿಣುಕಸ್ಯ ಏವಂ ಜಲ ಪರಮಾಣೋಃ ಯಃ ಸಂಯೋಗಃ ಸಹ ಪರಮಾಣುದ್ವಯ ಸಂಯೋಗಜನ್ಯಃ ಇತಿ ಸಹ ಏಕಃ ಸಂಯೋಗಜಃ ಅಪರ ಸಂಯೋಗಜ ಸಂಯೋಗಃ ಜಾತಃ ಜಲೀಯ ದ್ವಿಣುಕಸ್ಯ ಪಾರ್ಥಿವ ಪರಮಾಣುನಾ ಸಹ ತತ್ರಾಪಿ ಅಸಮವಾಯಿ ಕಾರಣಂ ಅಯಮೇವ ಪಾರ್ಥಿವ ಜಲ ಪರಮಾಣು ಸಂಯೋಗಃ ಇತಿ ಏಕೇನೈವ ಸಂಯೋಗೇನ ಸಂಯೋಗದ್ವಯಂ ಜಾಯತೆ ಪ್ರಷ್ಟುಮಿಚ್ಛಂತಿ ವಾ ತರ್ಹಿ ಧನಿಕ್ಷೇಪ ಅವಂತರ ಚರ್ಚಾ ಇದಾನಿಂ ತೇಜಸ್ಸಂಯೋಗಃ ಪೂರ್ವಮೇವ ಪರಮಾಣವೇವ ಸ್ವೀಕೃತಃ ಇತಿ ಮತ್ವಾ ತೇಜಸ್ಸಂಯೋಗಃ ತತ್ರೇ ಭವತಿ ಇತಿ ಕೃತ್ವಾ ತತ್ರ ದೇಶಸಂಬಂಧ ನಾಪೇಕ್ಷತೆ ಇತಿ ವಕ್ತವ್ಯಂ ವಾ ಅನ್ಯತ್ರ ದೇಶಸಂಬಂಧ ಗೃಹೀತಃ ಇತಿ ಕೃತ್ವಾ ಸರ್ವತ್ರಾಪಿ ಅತ್ರಾಪಿ ತತ್ರ ಸಾಂಶತ್ವಂ ಅಂಗೀಕರ್ತವ್ಯಂ ವಾ ಇತಿ ವಿಪ್ರತಿಪತ್ತಿ ಅನ್ಯತ್ರ ಪ್ರಸರತೆ ಪ್ರಶ್ನೆ ತಾತ್ಪರ್ಯಂ ಕಿಂ ಇದಾನಿಂ ಕಥಮಸ್ತಿ ಪೀಲು ಭಾಗವಾದಂ ಆಶ್ರಿತಿ ಇಲ ಪ್ರಕ್ರಿಯಾ ಅದೇ ತದೇವ ಇದಾನಿಂ ತತ್ರ ವಿವಾದ ನ ಭವಿಷ್ಯ ಇದಾನಿಂ ಭಾಗವಾದೇ ವಿವಾದ ಅದೇ ತತ್ರ ಮಯಾ ತಥಾ ಪ್ರಶ್ನಃ ಸಹ ಪೃಚ್ಛತಿ ಪರಮಾಣು ಏವ ಸಾಂಶತ್ವಂ ಅಂಗೀಕರ್ತವ್ಯಂ ವಾ ಸಂಯೋಗಸ್ಯ ಪ್ರದೇಶವೃತ್ತಿತ್ವಂ ಅಂಗೀಕೃತ್ಯ ಅಥವಾ ನಿರಂಶತ್ವಂ ಅಂಗೀಕೃತ್ಯ ಸಂಯೋಗಸ್ಯ ವ್ಯಾಪ್ಯವೃತ್ತಿತ್ವಂ ಅಂಗೀಕರ್ತವ್ಯಂ ವಾ ಇತಿ ಪರಮಾಣೋ ನಿರಂಶತ್ವಂ ತೈ ಸಾಧಿತಂ ಪೂರ್ವಮೇವ ಸಿದ್ಧ
ಸಿದ್ಧವಾದ ಸ್ಥಿತಃ ಪರಮಾಣು ನಿರಂಶಃ ಸಾಂಶತ್ವೇ ಅನವಸ್ಥಾ ಇತ್ಯಾದಿ ಸಾಧಿತಂ ತೈ. ಅತಃ ಪರಮಾಣು ನಿರಂಶತ್ವೇ ಸಂಯೋಗ ಸಾಮಾನ್ಯ ಅವ್ಯಾಪ್ಯ ವೃತ್ತಿ ಚೇತ್ ಅಯಂ ಕ್ಲೇಶಃ. ಇತೋಪಿ ಅತ್ರ ಏವಂ ವಿಶೇಷಃ ಜಾತಃ. ಈದೃಶ ಸ್ಥಳೇ ಆಹತ್ಯ ಸಂಯೋಗತ್ರಯಂ ಉತ್ಪದ್ಯತೆ. ಏಕಃ ದ್ವಿಣುಕ ಪಾರ್ಥಿವ ದ್ವಿಣುಕ ಜಲ ಪರಮಾಣು ಸಂಯೋಗಃ, ಅಪರಃ ಜಲೀಯ ದ್ವಿಣುಕ ಪಾರ್ಥಿವ ಪರಮಾಣು ಸಂಯೋಗಃ, ತೃತೀಯಃ ತಯೋಃ ದ್ವಿಣುಕಯೋಃ ಪರಸ್ಪರಂ ಸಂಯೋಗಃ. ಸಹ ಯಃ ಪರಸ್ಪರಂ ಜಾಯಮಾನಃ ಸಂಯೋಗಃ ಸಹ ದ್ವಿಣುಕೋತ್ಪತ್ತೇ ಅಗ್ರಿಮಕ್ಷಣೇ ನ ಭವತಿ, ಸಹ ತೃತೀಯ ಕ್ಷಣೇ ಜಾಯತೆ. ಯತಃ ತಯೋಃ ಪರಸ್ಪರ ಸಂಯೋಗಾರ್ಥಂ ದ್ವಿಣುಕ ಪ್ರತಿಯೋಗಿಕೋ ವಾ ಅನಿಯೋಗಿಕೋ ವಾ ಕಶ್ಚಿತ್ ಸಂಯೋಗಃ ಅಪೇಕ್ಷತೆ. ಸಮವಾಯಿ ಕಾರಣಂ ಕೇನಚಿತ್ ಸಹ ಸಂಯುಕ್ತಂ ಚೇದೇವ ಸಹ ಸಂಯೋಗಃ ಉತ್ಪಾದಯಿತುಂ ಶಕ್ಯತೆ. ಅತಃ ದ್ವಿಣುಕದ್ವಯ ಸಂಯೋಗಃ ಯಃ ಜಾತಃ ಸಹ ಪಾರ್ಥಿವ ದ್ವಿಣುಕ ಜಲ ಪರಮಾಣು ಸಂಯೋಗಜನ್ಯಃ ಸಂಯೋಗಜನ್ಯಃ ಏವಮೇವ ಜಲದ್ವೇಣುಕ ಪಾರ್ಥಿವ ಪರಮಾಣು ಸಂಯೋಗಜನ್ಯಶ್ಚ ಇತಿ ದ್ವಾಭ್ಯಾಂ ಸಂಯೋಗಾಭ್ಯಾಂ ಏಕಃ ತೃತೀಯಃ ಸಂಯೋಗಃ ಉತ್ಪದ್ಯತೆ. ಇತಿ ಈದೃಶ ಸ್ಥಳೇಷು ಆಹತ್ಯ ತ್ರಯಃ ಸಂಯೋಗಃ ಉತ್ಪದ್ಯಂತೆ. ಇತಿ ಕಾರ್ಯೇಪಿ ಸಂಯೋಗೇ ಕಿಂಚಿತ್ ವೈಜಾತ್ಯಂ ವರ್ತತೆ. ಏಕಾತ್ ಏಕಸ್ಯ ಉತ್ಪತ್ತಿಃ, ದ್ವಾಭ್ಯಾಂ ಏಕಸ್ಯ ಉತ್ಪತ್ತಿಃ, ಬಹುಭ್ಯಃ ಏಕಸ್ಯ ಉತ್ಪತ್ತಿಃ. ದ್ವಾಭ್ಯಾಂ ಏಕಾತ್ ಬಹುನಾಮಪಿ ದ್ವಯೋಃ ಉತ್ಪತ್ತಿಃ, ಏಕಸ್ಮಾತ್ ಏಕಸ್ಯ ಏಕಸ್ಮಾತ್ ದ್ವಯೋಶ್ಚ ಇತಿ ಕಾರ್ಯೇಪಿ ವೈಜಾತ್ಯಂ ಅಸ್ತಿ. ಇತಿ ಏವಂ ಸಂಯೋಗಜ ಸಂಯೋಗೇ ವೈಜಾತ್ಯಂ ದೃಶ್ಯತೆ. ಸರ್ವಸ್ಯಾಪಿ ಸಂಯೋಗಸ್ಯ ನಾಶಃ ಪರಂ ಆಶ್ರಯನಾಶಾತ್ವಾ ಭವತಿ ಅಥವಾ ವಿಭಾಗಾತ್ವಾ ಭವತಿ. ಇದು ತು ಸರ್ವಸಿದ್ಧಂ ಅಸ್ತಿ. ಇದೆ ಏತಾವದುಕ್ತ್ವಾ ವಿರಮ. ಎತೇಷಾಂ ವಾಕ್ಯಾರ್ಥಾಃ ಪ್ರಾಯಃ ಪ್ರದತ್ತಾತ್ ಕಾಲಾತ್ ಪೂರ್ವಮೇವ ಅವಸಿ